श्रीशैलमौलिपालितं कृपाकरं नीलनीलमिन्द्रनीलनीलकान्तिमोहनं बालनीलचारुकोमलालकं विलासगोपाल बालचारचोर बालकृष्णमाश्रये। इन्दुकुन्दमन्दहासमिन्दिराधराधरं नन्दगोपनन्दनं सनन्दनादिवन्दितं नन्दगोधनं सुरारिमर्दनं समस्तगोपाल बालचारचोर बालकृष्णमाश्रये। वारिहारहीरचारुकीर्तितं विराजितं द्वारकाविहारमम्बुजारि सूर्यलोचनं भूरिमेरुधीरमादिकारणं सुसेव्य गोपाल बालचारचोर बालकृष्णमाश्रये। शेषभोगसायिनं विशेषभूषणोज्ज्वलं घोषमानकिङ्किणी विभीषणादिभूषणं शोषणाकृताम्बुधिं विभीषणार्चितं पदं गोपाल बालचारचोर बालकृष्णमाश्रये। पण्डिताखिलस्तुतं पुण्डरीकभास्वरं कुण्डलप्रभासमानतुण्डगण्डमण्डलं पुण्डरीकसन्नुतं जगन्नुतं मनोज्ञकं गोपाल बालचारचोर बालकृष्णमाश्रये। आञ्जनेयमुख्यपाल वानरेन्द्रकृन्तनं कुञ्जरारिभञ्जनं निरञ्जनं सुधाकरं मञ्जुकञ्जपत्रनेत्रराजितं विराजितं गोपाल बालचारचोर बालकृष्णमाश्रये। रामणीय यज्ञधाम भामिनी वरप्रदं मनोहरं गुणाभिराममुन्नतोन्नतं गुरुं सामगान वेणुनादलोलमर्चितास्तकं गोपाल बालचारचोर बालकृष्णमाश्रये। रङ्गदिन्दिराङ्गमङ्गलाङ्गसौर्यभासदा सङ्गदासुरोत्तमाङ्ग अङ्गकप्रदायकं तुङ्गभैरवाभिराममङ्गलामृतं सदा गोपाल बालचारचोर बालकृष्णमाश्रये। बालकृष्ण पुण्यनामलालितं सुभाष्टकं ये पठन्ति सात्विकोत्तमा सदा मुदाच्युतं राजमानपुत्रसम्पदादि शोभनानि ते साधयन्ति विष्णुलोकमव्ययं नराश्च ते।